गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। ॐ महागणपतये नमः। शं च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वसश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्था च मे भर्ता च मे क्षेमश्च मे धितिश्च मे विश्वं च मे महश्च मे संविच्च मे ख्यात्रं च मे सोश्च मे प्रसोश्च मे शिरं च मे लयश्च मरुतं च मे मृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुषा च मे सुधिनं च मे। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उथोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। यात इषुः शिवतमा शिवं बभूवते धनुः। शिवा शरव्या यातवतया नो रुद्रमृडया। याते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुवासन्तमया गिरिशन्ताभिचाकशीः। यामिषुं गिरिशन्तहस्ते बिभर्षस्तवे। शिवां गिरित्रतां कुरु माहि पुंसीः पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्छावधामसि। यथा नः सर्वमिज्जगत यक्ष्मगुं सुमना असत्। अध्यवोचदधिवक्ता प्रथमो देव्योऽभिषक्। अहिकुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्या। असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। ये चेमागुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैशागुं हेत ईमहे। असौ योपसर्पति नीलग्रीवो विलोहितः। उतैनं गोपा अदृशान्नदृशन्नुतहार्यः। उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अथो ये अस्य सत्त्वानोऽहं तेभ्योः करन्नमः। प्रमुञ्च धन्वनस्तमुपयोरार्नियोर्याम्। याश्च ते हस्त इषवः पराथा भगवो वप। अवतध्यतनुस्त्वगुं सहस्राक्षसथे सुधे। निशीत्य शल्यानामुखा शिवो नः सुमना भव। विध्यं धनुः कपर्दिनो विशल्यो बाणवागुमुत। अनेशन्नः शेषव आपुरस्य निषङ्गतिः। या ते हेतिर्मीढुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। नमस्ते अस्त्वायुधायाना तथैधृष्णवे। उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो य इसुतिस्तवारे अस्मन्निधेहिताम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकाराय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान् ये दिशां च पतये नमो नमो वृक्षे भ्रूहरिकेशेभ्यः पशूनां पतये नमो नमः। सस्पिञ्चराय त्विषीमते पतीनां पतये नमो नमो। बभ्लुषाय विव्याधिने ज्ञानां पतये नमो नमो। हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो। भवस्य हेत्यै जगतां पतये नमो नमो। रुद्राय तथा विने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्ष्याणां पतये नमो नमो भुवन्तये वारिवस्त्रिधाय औषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिन इसुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायोर्नां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रीकाविभ्यो जिगाघुंसद्भ्यो मुष्णतां पतये नमो नमोऽसि मद्भ्यो नक्तं चरद्भ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वावीभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः सपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः। नमः आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नमः उकनाभ्यस्तृगुंहतीभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानीभ्यश्च वो नमो नमः क्षत्रुभ्यः संग्रहितृभ्यश्च वो नमो नमः तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यः स्वनेभ्यश्च वो नमो नमः सभ्यः सपतिभ्यश्च वो नमः। नमो भवाय च रुद्राय च नमः सार्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्ठाय च नमो मीढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नम आशवे चाचिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय चावस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च पुत्र्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याय च क्षेम्याय च नम ऊर्वार्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्द्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुसेनाय चाशुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरूथिने च नमो पिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च। नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृशाय च नमो तोताय च प्रहिताय च नमो निषण्डिने चेषुधिमते च नमः तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च भद्राय च नमः कात्याय च नीत्याय च नमः सोद्याय च सरस्याय च नमो नात्याय च वैशन्ताय च नमः कोप्याय च वत्याय च नमो वर्त्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः इद्रियाय च तप्याय च नमो वार्त्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः धाराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूर्त्याय च नमः पार्याय च वार्त्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय चालाद्याय च नमः शक्ताय च भेज्ञाय च नमः सिकत्ताय च प्रवाह्याय च नमः इरिञ्जाय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठाय च गृह्याय च नमः तप्याय च गेह्याय च नमः कात्याय च गह्वरेष्ठाय च नमो हृदायाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलभ्याय च नमः कूर्याय च सूर्याय च नमः पर्ण्याय च पर्णसज्जाय च नमो भगुरमानाय चाभिघ्नते च नमः आकितते च प्रज्ञितते च नमो वह्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विच्छिन्नकेभ्यो नमो विचिन्वत्केभ्यो नमः आनेर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्राग्नीललोहिता येषां पुरुषाणामेषां पशूनां मा रोमो येषां किञ्चना ममत् या ते रुद्रशिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृतजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्। गुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाशितिकण्ठाः सर्वा अधः क्षमच्चराः नीलग्रीवाशितिकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्कपर्दिना ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनात्मे ये पथां पथि रक्षयाैरभृदायव्युधः ये तीर्थानि प्रचरन्ति श्रीकावन्तो निषाङ्गिनः य एतावन्तश्च भूम्यागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यामेऽन्तरिक्षे ये दिवि ये क्षामानं वातो वार्ष्यमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते अं विस्मयश्च नो त्वेष्ठितं भोजम्भे दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु योषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। तमुष्टुहि यस्सुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वाः